श्रीगणेशाय नमः। अथ श्री शिवगौरी स्तोत्रम्। श्रीनिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये उदयारुणाद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनी सौन्दर्यस्य महीं नवाब्दवयसां गौरीं कुलालापिनीं माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिकादुहितरां लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमस्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको अरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडाम् अन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं
चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणां ज्ञानयोगनिधिं विश्व गुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्री सांब सदाशिवार्पणमस्तु। श्रीनिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये उदयारुणाद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनी सौन्दर्यस्य महीं नवाब्दवयसां गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिकादुहितरां लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमस्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोऽव्यात् अरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडाम् अन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने
जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बरम् भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणम् ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्री सांब सदाशिवार्पणमस्तु। श्रेणिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये उदयारुणाद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनी सौन्दर्यस्य महीं नवाब्दवयसां गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिकादुहितरां लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमस्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोऽव्यात् अरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडाम् अन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्ताम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रेणिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं
भुवनेश्वरीं भजामः। बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये। कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने। जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम्। दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बरम्। भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणम्। ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम्। एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्री सांब सदाशिवार्पणमस्तु। श्रीनिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम्। ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये। उदयारुणाद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनी सौन्दर्यस्य महीं नवाब्दवयसां गौरीं कुलालापिनीं माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिकादुहितरां लीलासमुद्रां भजे। चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम्। अपराजितनामधेयमस्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान्। अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोऽव्यात् अरुणाभः परमेश्वरी सहायः। रक्तां विचित्रवसनां नवचन्द्रचूडाम् अन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम्। उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तं
अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बरम् भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणां ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्री सांब सदाशिवार्पणमस्तु। श्रीनिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये उदयारुणाद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसां गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिकादुहितरां लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमस्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोऽव्यात् अरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडां
अन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणम् ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्री सांब सदाशिवार्पणमस्तु। श्रीनिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये उदयारुणाद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसां गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिकादुहितरां लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णम् सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमस्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात्
परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको व्यात् अरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडाम् अन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बरम् भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणाम् ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्री सांब सदाशिवार्पणमस्तु। श्रीनिपाश पुष्पसरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये उदयारुणाद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनी सौन्दर्यस्य महीं नवाब्दवयसां गौरीं कुलालापिनीं माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिकादुहितरां लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं
सौन्दर्यराशिवपुषं दशवर्षदेश्यम् वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमस्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोऽव्यात् अरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडाम् अन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बरम् भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रीशाम्ब सदाशिवार्पणमस्तु। श्रीनिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये उदयारुणाद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसां गौरीं कुलालापिनीं
माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनी बालां श्रीललिताम्बिकादुहितरां लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमस्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोऽव्यात् अरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडाम् अन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणम् ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्री सांब सदाशिवार्पणमस्तु। श्रीनिपाश पुष्पसरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये
उदयारुणाद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अञ्चत् पञ्चशिखोच्च मञ्च निकटे चक्रासनाध्यासिनी सौन्दर्यस्य महीं नवाब्दवयसां गौरीं कुलालापिनी माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनी बालां श्रीललिताम्बिका दुहितरां लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमस्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोऽव्यात् अरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडाम् अन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्ताम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्री सांब सदाशिवार्पणमस्तु। श्रीनिपाशपुष्पसरपुण्ड्रचापकैः
करपङ्कजैः कलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये उदयारुणाद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनी सौन्दर्यस्य महीं नवाब्दवयसां गौरीं कुलालापिनीं माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिकादुहितरां लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमस्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोऽव्यात् अरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडाम् अन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुसकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व
साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रीशाम्ब सदाशिवार्पणमस्तु। श्रीनिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनी सौन्दर्यस्य महीं नवाब्दवयसां गौरीं कुलालापिनीं माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिकादुहितरां लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमस्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोऽव्यात् अरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडाम् अन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य ह्रष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्ताम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम्
आत्ममायारतं देवमवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणाम् ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्री सांब सदाशिवार्पणमस्तु।